ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். இன்று வசந்த பஞ்சமி. ஒரு மாக மாசத்தின் சுக்ல பஞ்சமி ஆகிய வசந்த பஞ்சமி அன்றுதான் ஸ்ரீ சங்கர பகவத் பாதர் கைலாயத்திலிருந்து இங்கு வந்து சேர்ந்தார் என்பதாக ஐதீகம். அதனால் இந்த தினத்தில் உமாமகேஸ்வர ஸ்தோத்திரம் பாராயணம் செய்ய வேண்டும் அப்படின்னு சொல்லப்பட்டுள்ளது. ஸ்ரீ சங்கர பகவத் பாதர் யோக சக்தியால் கைலாயம் சென்றார். அங்கு சாம்ப பரமேஸ்வரன் அவருக்கு சந்திரமௌலீஸ்வரர் என்று அழைக்கத்தக்க யோக போக வர சித்தி முக்தி ஆகிய 5 ஸ்படிக லிங்கங்களையும் சௌந்தர்ய லஹரி என்ற தலை சிறந்த தேவி ஸ்தோத்திரத்தையும் அருளினார். லோகத்திற்கு சர்வவித ஸ்ரேயஸும் ஏற்படும் பொருட்டு தினமும் மும்முறை பூஜிக்கும்படி உத்தரவிட்டார். அந்த லிங்கங்களுக்குள் யோகலிங்க மூர்த்தியை நமது காமகோட்டி ஆச்சாரியர்கள் தாமே தமது திருக்கரங்களால் அவ்வாறு பூஜிக்கிறார்கள். ஸ்ரீ பகவத்பாதர் மற்ற லிங்கங்களை கேதாரம், நேபாளம், துங்கபத்ரா சங்கமம், சிதம்பரம் ஆகிய கஷேத்திரங்களில் பிரதிஷ்டை செய்தார். இது சிவ ரகசியம், மார்க்கண்டேய சம்ஹிதை முதலிய அநேக பிரமாண நூல்களால் தெரிகிறது. இந்த மாக மாசத்தின் சுக்ல பஞ்சமியாகிய வசந்த பஞ்சமி என்றே சுவாமி நமக்கு வந்து சேர்ந்தார் என்பது ஸ்ரீமடத்து ஐதீகம். அதனால் இன்று ஸ்ரீமடத்தில் விசேஷ பூஜை நடைபெறுகிறது. நாமும் இந்த சுக்லபக்ஷ வசந்த பஞ்சமி தினத்தில் உமாமகேஸ்வர ஸ்தோத்திரம் பாராயணம் செய்யலாம். திருமணம் நடக்க வேண்டியவர்களுக்கு நல்ல வாழ்க்கை துணை அமைய, திருமணமான தம்பதிகளின் ஒற்றுமை மேலோங்க, நீண்ட ஆயுள் மற்றும் செல்வங்களை பெற துதிக்க வேண்டியது இந்த உமாமகேஸ்வர ஸ்தோத்திரம். இந்த ஸ்தோத்திரத்தை 3 வேளை தினமும் பாராயணம் செய்பவர்கள் சக்கல சௌபாகியங்களையும் பெற்று ஆயுள் ஆரோக்கியத்துடன் 100 ஆண்டுகள் வாழ்ந்து முடிவில் சிவலோகம் பெறுவர் அப்படின்னு இந்த ஸ்தோத்திரத்தோட பலஸ்ருதி சொல்றது. நம்ம ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்ரீ உமாமகேஸ்வர ஸ்தோத்திரம். நம சிவாபியாம் நவயௌவனாபியாம் பரஸ்பராஸ்லிஷ்டவபுர்தராபியாம் நகேந்திர கன்யா விருஷகேதனாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் நவயௌவனாபியாம் பரஸ்பராஸ்லிஷ்டவபுர்தராபியாம் நகேந்திர கன்யா விருஷகேதனாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் சரசோத்சவாபியாம் நமஸ்கிருதாபீஷ்டவரப்ரதாபியாம் நாராயணேனார்ச்சித பாதுகாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் விருஷவாகனாபியாம் விரிஞ்சி விஷ்ணுவேந்திர சுபூஜிதாபியாம் விபூதி பாட்டீர விலேபனாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் ஜகதீஸ்வராபியாம் ஜகத்பதிபியாம் ஜய விக்ரஹாபியாம் ஜம்பாரி முக்யைரபிவந்திதாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் பரமௌஷதாபியாம் பஞ்சாக்ஷரி பஞ்சரரஞ்சிதாபியாம் பிரபஞ்ச சிருஷ்டி ஸ்திதி சம்ஹிருதாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் அதிசுந்தராபியாம் அத்யந்தமாசக்த ஹிருதம்புஜாபியாம் அசேஷலோகைகஹிதங்கராபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் கலிநாசனாபியாம் கங்கால கல்யாணவபுர்தராபியாம் கைலாசசைலஸ்திததேவதாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் அசுபாபஹாபியாம் அசேஷலோகைகவிசேஷிதாபியாம் அகுண்டிதாபியாம் ஸ்மிருதிசம்ருதாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் ரதவாகனாபியாம் ரவீந்து வைஸ்வானரலோச்சனாபியாம் ராகாசசாங்காபமுகாம்புஜாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் ஜட்டிலந்தராபியாம் ஜராமிருதிப்யாம் ச விவர்ஜிதாபியாம் ஜனார்தனாப்ஜோத்பவ பூஜிதாபியாம் நமோ நம சங்கர பார்வதீபியாம் நம சிவாபியாம் விஷமீக்ஷணாபியாம் பில்வச்சதாமல்லிகதாமபிருத்யாம் சோபாவதி சாந்தவதீஸ்வராபியாம் நமோ நம சங்கர பார்வ पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयी रक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयी रक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति शतायुरान्ते शिवलोकमेति शतायुरान्ते शिवलोकमेति। इति श्री उमामहेश्वर स्तोत्रं सम्पूर्णं। श्री गुरुभ्यो नमः। आदिशंकर विरचित श्री सौन्दर्य लहरी। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं शौरिकी कथमपि सहस्रेण शिरसां हरः संक्षुध्यैनं भजति बसितो धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिजरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुराणारी भूत्वा पुररिपुमपेक्षोपमणयत् स्मरेऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरतः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीदाम करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणान् पाशं श्रेणिमपि ददाना करतलैः पुरस्तादास्तान्नः पुरमतितु आहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिव पर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं। महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्टानि हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरहसि पत्या विहरसि। सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः। अवाप्य स्वां भूमिं भुजगणिभमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद् वसुदलकलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव चरणकोणाः परिणताः। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रः कल्पन्ते कथमपि विरिञ्चादिगणैः। विरिञ्चिः प्रभृतयः। यदा लोकौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिश सायुज्य पदवीं। नरं वर्षीयांसं नयन विरसं नर्म सुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः। गलद्वेणी बन्धः कुचकलश विस्रस्तसिचया हठात्रुढ्यत् काञ्च्यः विगलितदुकूला युवतयः। क्षितौ 56 द्विसमधिकपञ्चाशदुदके हुताशे 62 चतुरधिक 50 दिवि 32 मनसि च 64 ये मयूकास्तेषामप्युपरि तव पादाम्बुजयुगं। शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रा सत्राणस्फटिकगुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीर द्राक्षा मधुरि मधुरीणाः फणितयः। कवीन्द्राणां चेतः कमलवनबाला तपरुचिं भजन्ते ये सन्तः कतिचितरुणामेव भवतीं। विरिञ्चिः प्रेयस्यास्तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी। सवित्रेभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः। सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदन कमला मोद मधुरैः। तनुच्छायाभिस्ते तरुण तरुणि श्रीसरणिभिः दिवं सर्वाम् उर्वीमरुणिमणिमग्नां स्मरति यः। भवन्त्यस्यत्रस्य द्वणहरिण शालीन नयनाः सहोर्वश्यावश्या कति कति न गीर्वाणगणिकाः। मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तददः हरार्धं ध्यायेद्यो हरमहिषि ते मन्मथकलां। ससद्यः संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगां। किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः। ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया। तटिल्लेका तन्मीं तपन शशि वैश्वानरमयी निषण्णां षण्णामप्युपरि कमलानां तव कलां। महापद्माटव्यामृदितमलमायेन मनसा महान्तः पश्यन्तर्ददति परमानन्दलहरीं। भवानि त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः। तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां। त्वया कृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत्। यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं। जगत्सूते दाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीशस्तिरयति। सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञाम् आलम्ब्य क्षणचलितयोर्भ्रूलतिकयोः। त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता। तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन्मुकुलितकरोत्तं समकुटाः। विरिञ्चिः पञ्चत्वं रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं। वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ। जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः। प्रणामः संवेशः सुखमखिलम् आत्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम्। सुधामप्यस्वाद्यः प्रतिभय जरा मृत्युहरिणे विपद्यन्ते विश्वे विदिशतमकाद्यादिविशदः। करालं यक्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा। किरीटं वैरिञ्चं परिहर पुरः कैटबभिदः कठोरे कोटीरे स्खलसि जहि जम्बारि मकुटम्। प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते। स्वदेहोद्भूताभिर्गृणिभिरणिमाद्याभिरभितः निषेव्ये नित्ये त्वामहमिति सदा भावयति यः। किमाश्चर्यं तस्य त्रिनयन समृद्धिं त्रिणयतः महासंवर्ताग्निर्विरचयति नीराजनविधिम्। चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः। पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम्। शिवशक्तिः कामः क्षितिरतरविशीतकिरणस्मरोऽहं सशक्रस्तदनु च परामारहरयः। अमी हृल्लेखाभिस्तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम्। स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः। भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः। शरीरं त्वं शम्भो शशिमिहिर वक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम्। अतः शेषशेषीत्ययमुभय साधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः। मनस्त्वं व्योमत्वं मरुदसि मरुत्सारतिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परम्। त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे। तवाज्ञाचक्रस्थं तपन शशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता। यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि बालोकभुवने। विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसितां। ययोः कान्त्या यान्त्या शशिकिरणसारूप्य सरणेके विदूतान्तर्द्वान्ता विलसति चकोरीव जगति। समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महता मानसचरं। यदालापादष्टादशगुणितविद्या परिणतिः यदा दत्ते दोषाद् गुणमखिलम् अद्भ्यः पय इव। तव स्वादिष्टानि हुतवहम् अधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं। तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयार्द्रया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्ति स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्देन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्याम् एताभ्याम् उदयविधिमुद्दिश्य दयया सनाताभ्यां जज्ञे जनकजननी मज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्चाया चूरणशबलं चन्द्रशकलं तनुशौणासीरं किमिति न निबध्नाति दिशणां धुनोतु द्वान्तं नस्तुलितदलितेन्दीवरवणं गणस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमतनवाटी विटपिनां तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ति सिन्दूरं प्रबलकबरी भारतिमिर द्विषां बृन्दैर्बन्दी कृतमिव नवीनार्ककिरणम् अरालै स्वाभाव्यात् अलिकलभ सश्रीबिरलकैः परीतन्ते वक्त्रं परिहसति पङ्केरुहरुचिं धरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ते स्मरदहन चक्षुर्मधुलिखः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासात् उभयमपि सम्भूय च मितः सुधालेपस्योतिः परिणमति राकाहिमकरः भ्रुवभुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहःसूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामं ते सृजति रजनी नायकतया तृतीया ते दृष्टिर्दरदलित हेमाम्बुजरुचिः समादत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपादारादारा किमपि मधुरा भोगवतिका अवन्ते दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणं शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि ददति पुराम्बे तुश्चित्त प्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपति कुलोतं सकलिके तवा कर्णाकृष्टस्मरशरविलासं कलयतः। विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते। पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्धानुपरतान् रजःसत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव। पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः। नदशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम्। निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्यातु सन्तो धरणिधरराजन्यतनये। त्वदुन्मेषा जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः। तवापर्णे कर्णे जपनयन पैशून्यचकिता निलीयन्ते तोये नियतमणिमेषाशपरिकाः। इयं च श्रीर्बद्धचदपुट कवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति। दृशाद्रादीयस्यादरदलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे। अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरणिपातो हिमकरः। अराळन्ते पाळीयुगलमगराजन्यतनये न केशामादत्ते कुसुमशरकोदण्डकुतुकम्। तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानदिशनां। स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरतं। यमारुह्य द्रुह्यत्यवनिरतमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते। सरस्वत्या सूक्तेरमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलं। चमत्कारश्लाघा चलितशिरसः कुण्डलगणो जनत्कारैस्तारैः प्रतिवचनमाचष्टैव ते। असौ नासा वंशस्तु किनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितं। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता। न बिम्बं तद्बिम्बं प्रतिफलन रागादरुणितं तुलामद्यारोढुं कथमिव विलज्जेत कलया। स्मितज्योत्स्नाजालं तव वदन चन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमा। अतस्ते शीतांशोरमृतलहरीम् आम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्चिकधिया। अविश्रान्तं पत्युर्गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। यदग्रासीनाया स्फटिकदृशदच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। रणे जित्वा दैत्यान् अपहृतशिरस्त्रैर्कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः। विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातस्तव वदन ताम्बूलकबलाः। विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वया रब्धे वक्तुं चलितशिरसा साधु वचने। तदीयैर्माधुर्यैरपलपित तन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतं। कराग्रेण स्पृष्टं दृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुकुरधरपाणाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथङ्कारं ब्रूमस्तव चुबुकमौपम्यरहितं भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा दत्ते मुखकमलनाळश्रियमियम्। स्वतश्वेता काला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यददोहारलतिका गले रेकास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्द प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमाण युवते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः न केभ्यः सन्त्रस्यन् प्रथममतनात् अन्धकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया न काणामुद्योते नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्त कमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणं समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं यदा लोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन जडिते अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मादविदितवधू सङ्गरसिकौ कुमारवद्यापिर्द्विरदवदन क्रौञ्चदलनौ वहत्यम्बस्तम्भे रमदनुजकुम्भप्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचाभोगो बिम्बाधररुचिभिरन्तःशबलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढाणामजनिकमणीयः कवयिता हरक्रोधज्वालावलिभिरवलीडेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तर्गतं तनुभूतं व्योम प्रविशति वनाभिं कुहरिणीं स्थिरो गङ्गावर्तस्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रते लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्ते नारी तिलकशणकैत्रुट्यत इव चिरं ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्तेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत्तटघटितकूर्पासबिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिदानद्धं देवि त्रिवलिलवली वल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्। बिम्बात् आच्छिद्य त्वयि हरणरूपेण निदधे। अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्ब प्राग्भारस्तगयति लघुत्वं नयति च। करीन्द्राणां शुण्डान् कनककदली काण्डपटलीम् उभाभ्याम् ऊरुभ्याम् उभयमपि निर्जित्य भवति। सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि। पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गेते विषमविशिको बाढमकृत। यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नकाग्रच्छद्मानः सुरमकुटशानैकनिशिताः। श्रुतीनामूर्धानो ददति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ। ययोः पाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीररुणहरिचूडामणिरुचिः। नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते। असूयत्यत्यन्तं यदभिगणनाय स्पृहयति पशूनामीशानः प्रमदवनकङ्केलितरवे। मृषा कृत्वा गोत्रस्खलनमत वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते। चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुना। हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ। वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम्। पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटी कर्परतुलां। कथं वा बाहुभ्यामुपयमनकाले पुरभिदा यदादायन्यस्तं दृशति दयमानेन मनसा। नकैर्नाकश्रीणां करकमलसङ्कोच शशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ। फलानि स्वस्तेभ्यः किसलय कराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमणिशमह्नाय ददतौ। ददाने दीनेभ्यः श्रियमणिशमाशानुसदृशे अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति। तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम्। पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते केलं भवनकलहंसाण जहति। अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितः चलाता चक्षाणं चरणकमलं चारुचरिते। गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छाया घटितकपटप्रच्छदपटः। त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरे शृङ्गारो रसैव दृशां दोग्धि कुतुकम्। अराळकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे। वृषं तन्वी मध्ये भृतुरुरसि जारोह्य विषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा। कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम्। अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते। पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यमर्यादा तरलकरणानाम् असुलभा। तथा ह्येते नीता शतमकमुखा सिद्धिमतुलां। तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमराः। कलत्रं वैदात्रं कति कति भजन्तेन कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः। महादेवं हित्वा तव सति सतीनामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः। गिरामाहुर्देवीं द्रुहिण गृहिणीम् आगमविदो हरिः पत्नीं पद्मां हरसहचरीम् अद्रितनयां। तुरीया कापि त्वं दुरधिगम निस्सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी। कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थीं तव चरण निर्नेजनजलम्। प्रकृत्या मूकाणामपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसतां। सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतिः पातिव्रत्यं शिथिलयति रम्येन वपुषा। चिरं जीवन्नेव क्षपित पशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान्। प्रदीपज्वालाभिर्दिवसकरणीराजनविधिः सुधासूतेश्चन्द्रोफलजललवैरर्घ्यरचना स्वकीयैरम्बोभिः सलिलनिधि सौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियं। समानीतः पद्भ्यां मणिमुकुरतामम्बरमणिः भयादास्यादन्तस्तिमितकिरणश्रेणिमशृणः। ददाति त्वद्वक्त्रः प्रतिफलनमश्रान्तविकचं निरातङ्कं चन्द्रान् निज हृदय पङ्केरुहमिव। समुद्भूतस्थूलस्तनभरमुरश्चारुहसितं कटाक्षे कन्दर्पः कतिचन कदम्बद्युतिवपुः। हरस्य त्वद्भ्रान्तिं मनसि जनयन्ति स्म विमलाः भवत्या ये भक्ताः परिणतिरमीशामि यमुमे। निधे नित्यस्मेरे निरवधि गुणे नीति निपुणे निरागातज्ञाने नियमपरचित्तैकनिलये। नियत्या निर्मुक्ते निखिल निगमान्तस्तुतिपदे निरातङ्के नित्ये निगमय ममापि स्तुतिमिमाम्। इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्री गोविन्द भगवत्पाद शिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ श्री सौन्दर्यलहरी सम्पूर्णा। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः। अदनाः सदनाः सन्तु जीवन्तु शरदां शतम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। गुह्याति गुह्य गोप्त्री त्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात्मयि स्थिरा। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरी। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वरी। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम वेदरूपे। ॐ श्रीमात्रे नमः। श्रीगुरुभ्यो नमः।